अथ श्रीवेङ्कटेशप्रपत्ति। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तत्पक्षस्थलनित्यवासरसिकां तक्षान्ति संवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृत सर्वलोक सर्वज्ञक्षत्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रित पारिजात श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। आनूर्पुरार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्यो विकासि समुदित्वर सान्द्र राग सौरभ्य निर्भर सरोरुह साम्यवार्तां सम्यक् सुसागसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वज सुधा कलशातपत्रवज्राङ्कुशाम्बृहकल्पकशङ्खचक्रैः रेखामयध्वज सुधा कलशातपत्रवज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वसञ्चिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्रोदरत्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूत महेन्द्रनीलौ उद्यन्नखांशुभिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि समतिक्लममादधानौ कान्ताभवाङ्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमही तदनुरूपनिजानुभावनीलादिदिव्य महिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किलसान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्यानमद्विधि शिवादिकिरीटकोटिप्रत्युप्तदीप्तनवरत्नमः प्ररोरैः नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोः पदे परम इत्युदितप्रशंसौ यौ मध्ववुत्स इति भोग्य तयाप्तुपातौ भूयस्तथेति तव पाणितलप्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पाठाय तत्सदृशसारथिना त्वयैव यौधर्षित पाठाय तत्सदृशसारथिना त्वयैव यौदर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिकतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मन्मूर्ध्नि काल्यफने विकटाडवीक्षु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अम्लानकृष्य तव नीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायप्रपन्नजनता प्रथमावगाह्यौ मातुस्तना विवशिरोरुह मृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्द्र कृताञ्जलेन
सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकतयात्र दृगञ्जलेन सौम्यो भयतृमुनिना मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये श्रीशश्रया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवत्यगुणाय तुभ्यं स्याङ्किङ्करो वृषगिरीश न जातु मह्यम् इति श्रीवेङ्कटेशप्रपत्तिसमाप्तम्। अथ श्रीवेङ्कटेशप्रपत्तिः। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिं संवर्धिनीं पल्लवयुगलां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतः सर्वलोकः सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। आनूपुरार्पितसुजातसुगन्धिपुष्पसौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। सद्यो विकासि समुदित्व वरसान्द्ररागसौरभ्यनिर्भरसरोरुह साम्यवार्तां सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। रेखामयध्वजसुधाकलशातपत्रवज्राङ्कुशाम्बुरुहकल्पक शङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वविचिह्नैः श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांशुभिरुदत्सशाङ्खभासौ श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममादधानौ कान्ताववाङ्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। लक्ष्मीमहीतदनुरूपनि जानुभावनीलादि दिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। नित्यानमद्विधि शिवादिकिरीटकोटिप्रत्युत्पदीप्तनवरत्नमहः प्ररोहैः नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। विष्णोः पदे परम इत्युदित प्रशंसौ यौ मध्व उत्स इति भोग्यतयाप्युपातौ भूयस्तथेति तव पाणितलप्रदिष्टौ श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणं शरणं व्रजेति भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेशचरणं शरणं प्रपद्ये। मन्मूर्ध्निकालीयफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणं शरणं प्रपद्ये।
यदवनीतलकीर्न पुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये प्रायः प्रपन्नजनता प्रथमावगाह्यौ प्रायः प्रपन्नजनता प्रथमावगाह्यौ मातुस्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सत्वोत्तरैस्तसततसेव्यपदाम्बुजेन संसारतारकदयार्द्रदृगञ्चलेन सौम्योपयन्तृमुनिनां मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये श्रीशश्रिया घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवध्यगुणाय तुभ्यं स्यां किङ्करो वृषगिरीश न जातु मह्यम् इति श्रीवेङ्कटेशप्रपत्तिः सम्पूर्णम्।